ऋणविमोचन श्रीनरसिंहस्तोत्रम् देवताकार्यसिद्ध्यर्थम् सभास्तम्भसमुद्भवम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गम् भक्तानां वरदायकम् श्रीनरसिंहम् महावीरम् नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कत्रूज विषनाशनं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्दिभयनाशनम् श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये प्रगलादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये गृहग्रहैः पीडितानां भक्तानाम् अभयप्रदं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनरसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणविमोचनसंहितम् अन्ध्रुनि जायते सद्योधनं शीघ्रमवाप्नुयात् इति श्रीनरसिंहपुराण ऋणविमोचन नरसिंहस्तोत्रं सम्पूर्णम्।